नमो वयं वै क्षमणागमहे समे कामान्मग्यं कामेश्वरै क्षमणादात कुबेराय क्षमणाय महाराजाय नमः। वेदोत्तमन्तोपचार शिवाय स्वदा। 5 वाटे शुक्लाम्बादं विष्णुं शशिवर्णं चतुर्भुजं भुजन्दमयं यादव्योपशान्ते मातृभ्योर्मातृभ्योर्मोकलदेवतागुणदेवतागण्यगर्भप्रीत्यर्थं शिवशक्ति अङ्गालपरमेश्वरी स्वामिनः देवतागणप्रीत्यर्थं रेणुका दुर्गा रेणुका परमेश्वरी सहित कालिकाम्बिका गोचनतन्नुस्वामिनः देवतागुणः नद्या नद्यानाम्याः रोहिणी नक्षत्र ऋषिपराशि ऋषभवासु रोहिणी नक्षत्रेण विक्रम विक्रमनाम्याः मूला नक्षत्र धनुष राशि धनुर्वासु मूलनक्षत्रेण युविका युविका नाम्याः प्रिया प्रिया नाम्याः अरुण अरुण नाम्याः दीपक दीपक नाम्याः अपु अपु नाम्याः जगन्नाथन जगन्नाथन नाम्याः कांता कांदा பேர் नाम्याः சொல்லுமா माधवन माधवन नाम्याः ललिता ललिता नाम्याः दीपक दीपक निर्भयत्वमजाड्यं वाक्पटुत्वम् इत्यादि अष्टबलसिद्ध्यर्थम् अतः नवग्रहेण देवतानां प्रसादेन मम कुटुम्ब तत्कालसम्भवित जातकरीत्या दशा भुक्ति सकलविध देहभुष्ट आरोग्यता सिद्ध्यर्थं कर्कराशि अधिपति चन्द्रग्रहेण मनसन्तोष मनशान्ति सिद्ध्यर्थं मेषराशि वृश्चिकराशि अधिपति अङ्गारकग्रहेण सकलविध सहोदर सहोदर्याणाम् उन्नत अन्योन्यता सिद्ध्यर्थं भूमिलाभ शीघ्रमेव सिद्ध्यर्थं शीघ्रमेव आलय निर्माणेन प्रसादेन सिद्ध्यर्थं मिथुनराशि कन्याराशि अधिपति बुधग्रहेण सकलविध वाक्विलास बुद्धिप्रकाश सिद्ध्यर्थं धनुराशि मीनराशि अधिपति गुरुग्रहेण सकलविध पापदोष निवारण सिद्ध्यर्थं पुत्र पौत्र अभिवृद्धि सिद्ध्यर्थं शीघ्रमेव कुटुम्बेन विवाहकालेन सम्भवित शीघ्रमेव सिद्ध्यर्थं वृषभराशि तुलाराशि अधिपति सकलविध शुक्रग्रहेण दोष निवारण सिद्ध्यर्थं धनकनक वस्तुवाहन लक्ष्मीकटाक्ष सिद्ध्यर्थं शीघ्रमेव कलत्रदोष निवारण सिद्ध्यर्थं माङ्गल्य धारणाख्यं शीघ्रमेव सिद्ध्यर्थं मकरराशि कुम्भराशि अधिपति ज्येष्ठादेवी नीलादेवी सहिताय शनीश्वर प्रसादेन। मम कुटुम्बेन प्रयाणकाल पादाच द्विचक्र त्रिचक्र चतुश्चक्र षट्चक्र त्रिचक्र आकाशविमाननौकदि प्रयाणकालेन अपमृत्यु दोषनिवारसिद्ध्यर्थं तत्काल जातकरीत्या सम्भवित शनिग्रहदोषाण निवारणसिद्ध्यर्थम् अत सकलराशि अधिपति सिंहिकादेवी समेत राहुग्रहेण सकलविध सर्पदोषनिवारणसिद्ध्यर्थं सकलराशि अधिपति केतुग्रहेण अष्टोदशत शिवालय, अष्टोदशत विष्णुआलय, अष्टोदशत अम्बालालय, अष्टोदशत कीर्तिकलितमूर्तिदर्शन शीघ्रमेव अनुकूल्यता प्रसादेन सिद्ध्यर्थं मम कुटुम्ब पितृदोषेण शीघ्रमेव सिद्ध्यर्थं राहुकेतुन सर्पदोष मम जातकरीत्या सर्पदोष अनुकूल्यता प्रसादेन सहितायाः दोषनिवारणेन सिद्ध्यर्थं महादेवताभ्यो नमः। अतः स्थलेन विशेष शिवशक्ति अङ्गालपरमेश्वरी समेताः रेणुका परमेश्वरी महाकालिकाम्बिका काटम्बिकस्याः मुनीश्वर स्वामिनः இருக்காங்க। चौडेश्वरी अम्बिकास्याः सप्लम्मा देवतायाः சக்தி அங்காள பரமேஸ்வரி பூங்காவனத்தம்மா पूङ्गावनतम्बिकस्याः கருமாரியம்மன் முத்துமாரியம்மன் கருமாயம்மன் முத்தமாயம்மன் தேவதாः காளிகாம்பா कुलस्वामी। अतः मम कुटुम्बेन कुलदेवता श्री महामुनीश्वर स्वामिनः देवता भ्यो नमः। पारम्पर्यदेवता इष्टदेवता कुटुम्बदेवता नान्दी क्षोभण सुमङ्गली देवतानां वैभवेन अनुग्रहप्रसादसिद्ध्यर्थं ब्राह्मी माहेश्वरी गौमाय वैष्णवाहि माहेन्द्र चामुण्ड महालक्ष्मी नासिंही असिताङ्गभैरव गुरुभैरव चण्डभैरव क्रोधभैरव उन्मत्तभैरव कपालभैरव भीष्णभैरव संहाभैरव इत्यादि अष्टभैरव सहितायाग स्वप्नाकृष्णभैरव भैरव्यम्बिकस्य प्रसादेन मम कुटुम्ब सकलविध विमोचनसिद्धिद्वारं कुटुम्बेन सन्तोष आनन्द अभिवृद्धिसिद्ध्यर्थं द्राविडदेशेन अधिवृष्टि सुवृष्टिमूलेन जलसंसिद्ध्यर्थम् अतः प्रार्थनापूर्वक अस्मिन् विशेषपूजेन शिवशक्ति अङ्गालपरमेश्वरी अम्बिकस्याः वार्षिकोत्सवदिनेन कलशरूपेण अग्निस्वरूपेण बिम्बस्वरूपेण होमाख्यं पूजाख्यं करिष्ये। ध्रुवन्तो राजवर्णो ध्रुवन्तो वो बृहस्पति ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं ताय मुहूर्तो अस्तु सुभोरस्तु। सूक्ष्माणवार्ताशोभेन सैवानि महालक्ष्मी पुण्यगंजन सुप्रसन्नाप्रसाद मुख्य चंद्रवदन्या चंद्र सहोदय अलोहन्यान पुष्टानायन पुष्कर शांता शुक्लांबायन बिल्वान यशस्विनि वसुंधरा उद्गायन जनका सिद्धि महाम्बिकस्याः वर्णादित्याङ्ग देवताभ्यो नमः। स्नानाख्यं स्नानाख्यं जयशपवित्रं पवित्रं सर्वावस्थागतस्य मुण्डवीकाक्ष सभाख्यां मन्त्रवसतिः आयुधाचूर्णं समर्पयामि। चन्दं परिकल्पयामि। कुङ्कुमसिन्धूराणि समर्पयामि। अभनत्यलङ्कास्य कुस्माक्षरां समर्पयामि। ध्यानं शिवधनेवैडं सर्वकल्याणमूर्तिं पौषिकमनस्तं मूषिकं क्षोभितेनाम् अरुणकुसमालां व्यालम्बोदन्तं हृदयनिवासं श्रीगणेशं नमामि। आवाहयामि तस्मात् समर्पयामि। मूलेन आवाहनस्थापनसंयोगसंयोगवन्दनावगुण्डन फलत्रय ज्योतिर्मकरं नमस्कारं मुदं सर्वोपचार पूजां समर्पयामि। महादेवताभ्यो नमः। सुगन्धधूपमार्पयामि। धूपं सुगन्धस्महां कमलासंयुक्तं धूपो यप्रतिप्रदामानात्यदेवतागुणिगे चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जले सन्निधिं धूपमार्पयामि। மட்டும் பண்ணுங்க. அது மங்களமாங்கல்யே ஜம்னே ஜெய்வா கோதாவரி சரஸ்வதி நர்மதே சிந்து காவேரி ஜலே சந்நிதிं மகாதேவதாய நமः। கற்பூரமங்கள நிஷாசனம் ஜோதி। रक्षान्धायमानः नमस्करोमि। एकादि मङ्गलदीपं प्रज्वाल्य मध्ये मध्ये 10 நிமிஷம் பிரச்சனைங்க। ओम ऐं श्रीं क्लीं सौः ओम नमो भगवते मातङ्गी श्वेतर्णो क्लीं क्लीं सर्वशृङ्गदौ सर्वसत्त्ववशृङ्ग सर्वलोकशृङ्ग सर्वं क्लीं ऐं क्रीं ह्रीं ऐं महादेवताभ्यो नमः। गङ्गे चैव चैव गोदावरी सागरे सन्निधिं कुरु। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके त्र्यम्बके गौरि नारायणीं नमोऽस्तुते। नन्दद्वाराद्वादशाडितपुष्टाकरीषु ईश्वरगुं सर्वभूतानां दासोपं जयन्ति मङ्गलाकाले भद्रकाली कपालिनी दुर्गाक्षमाशीर्वादात् स्वाहा नमोऽस्ते। कुसुमाक्षरां समर्पयामि। ॐ क्षं कृष्णवासेन संभवदने महावने महावयवे सर्वचत्वोपध्वंसनेव मन्दचेजनबोधं भूतान् बन्धबन्धविज्ञान चन्द्रचन्द्रेवाणि सदुष्टान् पक्षपक्ष ज्वालादिक्वेकादंसेपत्यङ्ग्वे क्षौं ह्रीं ॐ पट् महाप्रत्यङ्गायै नमः। ऐं ग्लौं ऐं नमः भगवते वात्ताले वात्ताले वाराहि वारागे वयं वयं अन्धे अन्धे नमः अन्धे अन्धे नमः जम्बे जम्बे नमो हे मोहे नमः स्तम्भे स्तम्भे नमः सर्वदुष्टपदुष्टानां सर्वेषां सर्वाक्कसिक्तचक्षुः मुखगजजिह्वा स्तम्भनं शीघ्रं वशमयीं क्लां डह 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 हुं अस्तापुटमहावाराह्यम्बिकस्याः आवाहयामि। ॐ सिंहध्वजा विद्महे खड्गस्ताय धीमहि तन्नो शिवशक्ति अङ्गालपरमेश्वरदेवतागुणावाहयामि सर्वभूतास्य ओमस्य श्रीमहामहामन्त्रस्य शिवऋषिः जगदीचन्द्रकृषिमहावादेवता ग्लौं बीजमं शक्तिराडाकीकृषिमहावाकडिमालसङ्केतपीवेन ऐं क्लौं नमो भगवद्वात्तारिवाद अङ्गुष्ठाभ्यः तर्जनीभ्यः मध्यमाभ्यः मन्देन्वानामिकाभ्यः सदुष्टानां सर्वेषां सर्वाक्कसिक्षमुखजिह्वा समङ्गदुषैगमशमैं क्लौं डवस्ताय महाम्बिकस्या देवताय नमः। ऐं क्लां नमो भगवद्वात्तारिवात्तारि हृदयाय नमः वाराय स्वाहा कवचाय हुन्दत्य षट् ध्यानम् सिन्दूरावणविग्रहाञ्जनेनां माणिक्यमौलीस्फुरात् कारानायकशेखरां स्मितमुखीं मापेन पक्षोहां पाणिभ्यां मणिपूर्णरत्नशकामत्तोत्पलं बिभ्रतीं सौम्यां रत्नघटस्थक्तचरणां ध्यायेत् पराम् अम्बिकाम् अरुणां करुणां तरङ्गिताक्षन्तपाशां पुष्पपुष्पबाणचापां मणिमादिपराविकामयोगैः अहमिद्ये विभावये भवानीम् अरुणमणिनिभाङ्गम् अग्निकेशं गण्डं नमगुदशूलं शक्त्यस्ते कपालम् अनलनयननादम् आसनं पद्मपीठं सकलभुवनमातां शीतलां मारूपं शीतलेदं जगन्मातां शीतलेदं जगत्पदां शीतलेदं जगदात्रीं शीतलायै नमो नमः। ध्यायामि आवाहयामि रत्नसिंहासनं समर्पयामि। मूलेन आवाहनस्थापन दिग्बन्धन अवकुण्ठन तालत्रय योनिमुद्रा नमस्कार मुद्रां समर्पयामि। सर्वोपचार पूजां समर्पयामि। महादेवताभ्यो नमः। धूपमाकरसाङ्गुणोरूपं सुगन्धस्मरणप्रासंयुक्तं धूपोऽयप्रतिप्रदां सुगन्धोमाकापयामि। धर्मोदास्यां समर्पयामि। பூ போட்டுருங்க. ओम जतो विद्वंसने वयमन्तर्जैन बोधान बंध बंध विज्ञान चंद्र चंद्र दुष्टान पक्ष पक्ष ज्वाला जिक्वेकगुंसे प्रत्यङ्ग्वे क्षौं ह्रीं हुं भट् महादेवताय नमः। ओम नमो वाराह्य देवेश देवेश देवी कवदेवी नेत्रदेवी अस्तदेवी दिव्यगाक्य गुरुपुणि सिद्धवगाक्य गुरुपुणि मानवगाक्य गुरुपुणि गुरु चतुष्षष्टिकोटिमयि गुरुमयि परम गुरुमयि परमेश गुरुमयि परापर गुरुमयि जम्बिनि मोहिनि स्तम्भिनि त्रिशक्तिपदमानुषि महावाराही नमो नमः। ओम जम्बिनि मोहिनि स्तम्भिनि त्रिशक्ति पदमानुषि महावा नमो नमः। अन्दिने गन्दिने जम्बिनि मोहिनि स्तम्भिनि पञ्चाशक्ति महावा नमो नमः। भामि माहेश्वरि वामा वैष्णवाहि इन्द्राणि चामुण्डा राकिनि याकिनि राकिनि डाकिनि काकिनि शाकिनि कोदिनि चामरा गणिस्तम्भ चामरा ग्रहणि स्तम्भ कृष्ण हलायुधाय चण्डो चण्डाय ब्राह्मणा सप्तशक्ति समन्विताय आयुधशक्ति सप्तमात्रिका आयुध भयवास विद्यावृष महावा नमो नमः। वात्तालि वाराहि वामुखि अन्दिनि उन्दिनि जम्बिनि मोहिनि स्तम्भिनि। महामहिषास अष्टशक्ति महामहिषास वाहन सहित सत्यवणिष महावाराय नमो नमः। चंबिनी इंद्राय अप्सरेभ्य सिद्धेभ्यो दाशेभ्यो अग्ने सदेभ्यो विश्वदेवेभ्यो विश्वकर्मणि यमाय मत्तेभ्यो युद्धजेभ्यो युद्धेभ्यो गोहिन्ये नित्येभ्यो राक्षसेभ्यो नित्येभ्यो गन्धर्वेभ्यो भूतगणेभ्यो वरुणाय वसभ्यो सोमाय कुबेराय देवेभ्यो ईशान ब्रह्म्य अस्मिभ्यां जन्मन्ते विनायकेभ्यो क्षेत्रबालाय सिंहाय महाकृष्णमिकादिदेवत्वान् पंचम महावाय नमो नमः। अय्यावताय पुण्डरीकाय वामनाय कुमलाय अंजनाय पुष्पदन्ताय सर्वभौमाय सुप्रतीकाय अय्यावताय सर्गस्थदल अष्टशक्ति सप्तमाय नमो नमः। हेतुक भैयव त्रिपान्तक भैयव अग्निजिह्व भैयव यमजिह्व भैयव एकपाद भैयव काल भैयव काल भैयव भीम भैयव अट्ट ईश्वर अचल भैयव भूप भैयव सप्तमाय महावाय नमो नमः। भगवती महादेवी नमस्तुभ्यं महादेवी नमस्ते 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 नमः। ओम सिंहध्वजा विद्महे खड्गहस्ताय धीमहि तन्नो शिवशक्ति अङ्गाल परमेश्वर देवता आवाहयामि। अरुणमणिनिभाङ्गम् अग्निकेशं करण्डं नमोकशूलं शक्तिहस्ते कपालम् अनलनयनादम् आसनं पद्मपीठं सकलभुवनमादां शीतलां माधवम् ऐं ह्रीं श्रीं ऐं क्लीं सौः ॐ नमो भगवते मातङ्गे श्वेतमोहसमग्निं ह्रीं श्रीं राजोशृङ्गे सवसीभूषुशृङ्ग मे वशमानय स्वाहा सौः क्लीं ऐं श्रीं ह्रीं ऐं महादेवता मातङ्गी अम्बिकस्य आवाहयामि। ओम ऐं ह्रीं श्रीं ऐं क्लीं सौः ॐ नमस्ते वसुन्धरे देवेषु देवेशिका देविका उचदेवी नेत्रदेवी हस्तदेवी कामेश्वरी भगवान् नित्यक्लिन्ने भैरुण्यवहा वह्निवासिनि महावज्रेश्वरी शिवदूते द्वैते कुसुन्दे नित्ये नीलपतिके विजयसमाज्वालामजित्य महानित्ये परमेश्वर परमेश्वरमिति स्म स्म उद्दिश्य चिन्तम लोपामुद्याम अगस्त्यामि कल्पनायामि मुक्तकेशीश्वरं दीपान् विष्णुदेवा प्रभाकर देवान् तेजो देवान् मनोदेव कल्याणदेव वासुदेवानन्द रत्नानन्दामि श्रीरामानन्दामि श्रीचक्रपद्मा देवदानि मासद्य लघि मासद्य गय मासद्य महि मासद्य विशद्ध सिद्धि वशत्व सिद्धि व्याकाम सिद्धि भुक्ति सिद्धि इत्यादि प्राप्त सिद्धि सर्वकाम सिद्धि माहेश काम विष्णुवार महाहिंदी चामुंड महालक्ष्मी संसोम सिद्धावणि सर्वात्म सर्वशंके सर्वोन्मा समांकुश सर्वकेज सर्वबीज सर्वयोन सर्वतिकण्डे सर्वलोकमचक्रस्वामिनि वेंकटयोगिनी श्रीचक्रदान देवता कामाकर्षणी बुद्ध्याकर्षणी अंगाकर्षणी श्रद्धाकर्षणी स्वस्ताकर्षणी रूपाकर्षणी रसाकर्षणी गदाकर्षणी चित्ताकर्षणी दयाकर्षणी सुताकर्षणी नामाकर्षणी बीजाकर्षणी आत्माकर्षणी अमृताकर्षणी चक्रस्वामिनि गुप्तयोगिनी श्रीचक्रदान देवता अनंकुसुमी अनंगमेकले अनंगमदने अनमनाथोयमनंगरेके अनंगवेगिने अनंकुशे अनंगमानसं चक्रस्वामिनि गुप्तत्व योगिनी श्रीचक्रदान देवता संक्षोभण सर्वदावणि सर्वाग्नि सर्व आनंदिनी सर्व सम्मोहनी सर्व स्तंभिनी सर्व जिम्मिनी सर्व शंके सर्वोन्मादिनी सर्व सर्व संपत् सर्वदंतशैले सर्व सौभाग्यदायक चक्रस्वामिनि संपदा योनि श्रीचक्रपञ्चमा देवता सर्व सिद्धिप्रद सर्व संपत्प्रद सर्व प्रियंकर सर्व कामप्रदे सर्व मंगलकारिणी सर्व दुःख विमोचन सर्व मृत्युप्रशमनी सर्व निवारिणी सर्वांग सुंदरी सर्व सौभाग्यदायिनी सर्व साधक चक्रस्वामिनि कुलोत्तीर्ण योगिनी श्रीचक्र सत्मान देवता है सर्वज्ञान सर्वशक्ति सर्वैश्वर प्रदान सर्वज्ञानमय सर्वज्ञानिवास सर्व सर्वाद स्वरूपे सर्वपापहरे सर्व आनंदमय सर्व रक्षस्कर स्वामी सर्वाभीष्ट वरपद रक्षस्कर स्वामी निगर्भ योगिनी श्रीचक्र सप्तमान देवता वासनी कामेश्वरी मोदिनी विमले अरुणी जयिनी सर्वेश्वरी कौणी चक्र स्वामिनी रहस्य योगिनी श्रीचक्र अष्टमान देवता भानी चाप निवासनं कृष्णी महाकामेश्वरी महावज्रेश्वरी मगा मगवाणी सरस्वती चक्र स्वामिनी अधिरहस्य योगिनी श्रीचक्रनामा देवता श्री श्री महाभट्टायक सर्वानंद मायारक्क स्वामिनी परापरहस्य योगिनी त्रिपुरे त्रिपुरेशी त्रिपुरसिद्धे त्रिपुराम्बा महात्रिपुरसुन्दरी महामहामागीश्वरी महामहाराज्ञी महामहाशक्ते महावगुप्ते महामहानप्ते महामहानन्दे महामहास्कन्दे महामहामहिषे महामहाश्रीचक्रनगर साम्राज्ञी नमस्ते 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 नमः महादेवताभ्यो नमः। तस्माक्षदान् समर्पयामि। स्वास्याम्। महादेवताय नमः। गङ्गे जमुने चैव गोदावरीं सरस्वती नर्मदे पवित्रं पवित्रं रामस्तागतो वाक्यां भजन्ति महादेवता पवित्रं पवित्रं वाम सर्वावस्थागतो यस्मरेण पुण्डरीकाक्षं सवाक्यां भजन्ति महादेवताय नमः। சூக்ஷ்மாயணவாத்மயாம சோபியான் சைவாணி மகாலட்சுமாசு அம்பாள் பின்னாடி பின்னாடி மட்டும். ஓம் க்ஷேண சூக்ஷ்மேண பசாம மகாஷ்மாசம் சோதய சாஹய வனன்மணிதலோபான கூரியான் வஸ்திராஜபான் கூரியான देवानि कामाक्षी भुवनेश्वरी नित्यसन्नभ सत्यनाथ भोपाय नमः महेश्वरी महादेवसंवैश्वम्बिकस्य श्रीमाता श्रीमहाराज्ञे श्रीमत्सिंहासनेश्वरी सम्भूता देवकायस्समुद्यता उद्यद्बाण सकस्सापातो बाहु समन्विता पाषाढ्यां गोदाङ्गाङ्कुशोज्ज्वल मनोरूपेक्षोदण्ड बन्ध तन्मांसायिक निचारण बाबूग मज्जत् ब्रह्माण्ड मण्डला चम्पकाशोक पन्नाग सौगन्धिकसत्कच कुविन्दमनुष्येणि कणत्कोटिमण्डिताष्टमी चन्द विभाजदलिकस्तशोभितं मुखचन्द कलङ्काविवेकनाभिवशेषक वदनस्म माङ्गल्य गृहतोणशल्यक भक्तलक्ष्मीप विवाह च मीनावलोचन नवचम्पक पुष्पाव नासा दण्डव्याताकान्ति दुष्काय नासा बाणवासकदं बमुञ्च विक्लुप्त कण्णुमनोह ताडन्दयुगले भूत तपन ओडुवमण्डल पद्मश आदर्श पै भाविकमोलभुः नैवेद्यं बिम्बश्ये नक्क आयत्कच शुद्धविद्याङ्ग अहङ्कात् द्विजपङ्क्ति द्विजज्वलकपूर्वेटि कामोद समाकर्ष्य दिगन्ध निजसल्लामादूय विनय वस्तकच्चिमण्डस्मृत बाबूय मज्जत् कामेश मानस अनागत सादृश्य चम्कशिवाद कामेशबद्ध माङ्गल्य शोध शोभित कन्द कनकाकड केयूय कमनि यभुजान्वितात्मकीव चिन्ताक्लोल मुक्ताप्लान्वित कामेश्वरपे रत्न मणिपतिपनस्तनाभ्यालवा लोमालतापलकुशि रक्षयोम दादार सामुन्ने मध्यमातन बाल पट्ट बन्धुवडतयानुनावण कौसुम्ब वस्त्र वासुत्कटे तटे रत्न किङ्किणि कागम्य रसनादाभू सकामेशनाथ सौभाग्य माध्वी उदयान्विता माणिक्यामुक्ताकार जानु द्वयवेद ಇಂದ ಗೋಪ ಸ್ನಾನ ಸ್ಮರ ತೂಣಾಪತಂಗಿಕ ಗೂಢ ಗುಲ್ಪಾ ಕುಂಡ ಪೃಷ್ಠ ನಕದೀಪ್ತಿಂ ಸಂಚಂಡ ನಮ ಜನ್ನತಮೋಗುಣ ಪದದ್ವಯ ವಾಜಾಲ ಪರಾಕ್ತ ಸವಿವಾ ಶಿಂಜಾನಿ ಮಂಜೀಯ ಮಂಡಿ ತಸ್ಸಿ ಪದಾಂಜ ವರಾಳಗಂಧ ವರಾಳಮಂದಕಂ ನಮಃ ಅಲಾಭೃಕ್ಷೇವತಿ ಸರ್ವಾನಂದಾಂಗಿ ಸರ್ವಾಭನುಭೋ ಶಿವಾ ಕಾಮೇಶ್ವರಂಕಾಸ್ತ ಶಿವಾ ಸ್ವಾಧೀನ ವಲ್ಲಭ ಸುಮೇ ಮದ ಸಿಂಹಸ್ಥ ಶ್ರೀಮನ್ನಗ ನಾಯಕ ಚಿಂತಾಮಣಿ ಹಾಂತಸ್ಥ ಪಂಚಬ್ರಹ್ಮಾಸನ ಮಹಾಪಟ್ಮಾಡಿ ಸಂತ ಕದಮೂಲ ಸುಧಾಸಾಗ ಮಧ್ಯಸ್ಥ ಕಾಮಾಕ್ಷಿ ಕಾಮದಾಯಿನಿ ದೇವಶಕನ ಸಂಗಾತ್ಮ ಸೂಯಮಾಣತ್ವೇ ಬಂಡಾಸೌದೋದ್ಯಂತ ಶಕ್ತಿಸೇನಾ ಸಮನ್ವಿತ ಸಂಪತ್ಕ ಸಮಾಗೌಡ ಸಿಂಧು ಸೇವದ ಅಶ್ವಾಡ ದೃಷ್ಟಿಕಾಷ್ಟ ಕೋಟಿ ಕೋಟಿ ಚಕ್ರತಾಗೌಡ ಸೌದ ಪುರಸ್ಕೃತ ಜಯ ಚಕ್ರತಾಗೌಡ ಮಂತ್ರಿ ಸೇವದ ಗಿರಿ ಚಕ್ರತಾಗೌಡ ದಂಡನಾಥ ಪುರಸ್ಕೃತ ಜ್ವಾಲಾಮಾಂಡ ಅಕ್ಷಿಪ್ತ ವಹಿನ್ಬಾಕ ಮಂತ್ರಿಕ ಬಂಡ ಸೈನ್ಯ ವದೋದುಕ್ತ ಶಕ್ತಿ ವಿಕ್ರಮಷ್ಟ ನಿತ್ಯ ಭಗತಮಾತೋಕ ನಿಗಿಚ್ಚಣ ಸಮರ್ಥಕ ಬಂಡಪತ್ವದೋದುಕ್ತ ಬಾಲ ವಿಕ್ರಮಂತಿ ನಿಂಬ ವಿಷಂಗ ವಿಷಕ ಬಾಣಗಣ ವಾಯಾಶಿವದ ರಾಮೇಶ್ವರ ತಾಲೋಪ ಕಲ್ಪಿತ ಮಹಾಗಣೇಶ ಬಂಡಾಸೋಮುಕ್ತ सहसा मुजारूढा सुधासाभिवर्षिणि ततुल्यता समशच्चक्रोपसमहाशक्ते गुण्यनुचन्दूतनीयसि भावानि भवनागम्य भवान्यकुटाकबद्धप्रिया भक्तमूर्ति भक्तसौभाग भक्तिप्रिया भक्तिगम्य भक्तिवशावयव शाम्भवी शारदाय दक्ष इवणिशामदाय शाङ्गैशैके साध्वी सह चन्दनिवाण षाडोदय शान्तिमति निराधारण निर्लेपणमलान्त्यानयाकारण निगुण निष्कला शान्त निष्कामण पुनञ्च मुक्ता निविका निष्पञ्चानया शनित्य शुद्धा नित्यबद्ध निरवध्यान निष्कारण निष्कलङ्का निरूपाणेषु निरागमदने निर्मदम निश्चिन्ता निहङ्कार निर्मोह मोहनाश निर्ममतां निष्पापापनाश निष्क्रोधक्रोशं निर्लोपलोपनाश निःसंशया संशय निर्भवनाश निर्विकल्पान्याबाल निर्भेदभेदनाश निर्नाश नित्यम निष्कर्णश्वै निस्तराणि यजगानया पायनत दुर्लभा दुःख मा दुःखा दुःखांसित दुष्ट दुरा दुराचार सम्यदोष सर्वान् सान्तिकरण समाधिकोजित सर्वशक्तिमयी सर्व मंगल सतिपद सर्वेश्वर सर्वमयी सर्वंत सर्वंतात्मिका सर्वतंत्र मनोन्मणि मागेश महादेवी महालक्ष्मी प्रिया महारो महाभोज महापादनाश महामाया महासत्व महाशक्ति महाधि महाभोगमैश्वर्य महावीय महाबल महाबुद्धि महासिद्धि महायोगेश्वरी महातंत्र महामंद महायंत महासन महायागमाद्य महाभयो भूत माहेश महाकल्प महातांड साक्ष महाकामेश मंशी महादिभो सुंदरी चतुष्षष्ट्योपचाराढ्य चतुष्षष्टिकलामय महाचतुष्षष्टिकोटि योगिनी देवता मनुविद्या चंद्रविद्या चंद्रमंडल मध्यगा चारूपचारासा जय चंद्रकलासा जय जय जगन्नाथ चक्रानिकेतना भागवती पद्मनायन पद्माकसम पंचपेदनासेना पंचब्रह्मस्वरूपिणि चिन्मय परमानंद विज्ञानलोपनि दानदात्य देवोपा धर्म धर्म विश्वरूपा जागनि स्वपन्थितैसात्म सुप्तामानात्मिका तोया सर्वावस्था सृष्टिकते ब्रह्मरूपा गुप्ते गोम संहाय देवोपा देवोदानकयो। सदाशिवानुगत पंचकत्वान भानुमंडल मध्यस्था भयवाणि पद्मासमुकुति पद्मनाभ सगोदरमेशं षोट्पन्नै पन्नभुवनवल सहस्राक्षी सवన सहस्राक्षी सहस्रपाद आधमकेरिजन्य उन्नाश्वदार निजज्ञायोपगमना पुण्य पुण्य पटपदा श्रुति सीमंत संदोग भूगोलिका सकल संदोग शक्ति समुद्र भूषण पूर्ण भोगिनी भुवनेश्वर अंबिका नारायण ऐ ब्रह्मे देवता नारायणी नादोपनामोपजित हिंगा हेमते हत्या योपदेव राज राजा राजीवलोष्णजनीरमणिरस्य किङ्कणमेकलगमा राखेण रति कामकाङ्कलारूप कदम्ब कुस्मप्य कल्याणि जगते कंदा करुणासागर कलावती कलालापा कान्ता कादम्बरी वरदा वामनगण वामनिवनकला विश्वादिका वेद वेद्या विन्द्यार्चन निवादिनी विविधात्यवेजनी विष्णुमाया वत्से क्षेत्रक्षे क्षेत्र क्षेत्रज्ञ देवमुक्त क्षेत्रपाल समृत विजय वमना वंदा वंदा उत्सल वामकेशी वैर्मण्डलवासे भक्तिमत्कल्पलतिका पशुपाचम संहता शेषपासन्ना सदा चावतापदं सन्दन सामना चन्द्रिका तारिणी तापसाध्या धनमध्यतमोपकाचिति तेजिका सूप्नि सात्माण्डलीभूता ब्रह्मानन्द पशु पश्यन्ति वा देवता अद्यमावेक भक्तमासंसि कामेश्वर संपूर्ण जया जालस्थोढ्यानपेटनलया बिन्दुमण्डल अह्वाकमाद्य साध्य प्रसाद साक्षी शाश्वत षड्गणा देवता षड्गुण्य वैभवन्तकृण निरूपम नियमन सुक्त नित्य षोडशोपा श्रीकण्ठा प्रभावति प्रभारूप प्रसद्रमेश्वरि मूल भगव्यक्त व्यक्त उक्त सोन्यापि निवदा काया विद्या विद्या महाकामेश्वरेण कुन्दलातकमुद्वक्ता तमो वेद बाणपद्मान्तं शिवदोति शिवाद्य शिवमूर्ति शिवङ्गै शिवप्रिया शिवपाशिष्टेष्ट अप्रमेय सुप्रकाश मनोवाचां गोच चिच्चक्ति जयन बालस्मिकडात्मिकायते व्याक्ति सन्ध्या द्विजपञ्चस्य तत्त्वास्तत्त्वैव पञ्चकोशस्त निशिमामगिमानित्यवनमशमनगुणि तत्तक्षिमडपाडगन्धभो चन्दनादङ्गी चाम्ब्य सुप्रिय कुशला कोमलागाय गोकुलक्लेश्वरी कुलकुण्डालया कोलमागतत्वसेव तत्त्वागणाथाम्बा तुष्टे पुष्टपदे तथे शान्ति सत्यमते कान्ति नन्दिनी विघ्नाशिनी तेजोवते तनलोकाक्षापणिमान्यं सिनीमाता मालयाश्वासे सुमुखेन निक्षुभ क्षोभणासायक कालकन्दी कान्तिमति क्षोभिणी सूक्ष्मरूपिणी वज्रेश्वरी वामदेवी अयोवस्थावस्था सिद्धेश्वरी सिद्धविद्या सिद्धमाता विशुद्धि चक्रनलय अक्तवनचदोष्ण कट्वाङ्गादिभषणवदनैकसमन्वितवायसन्नप्रियादुष्टोकवैङ्गै अमृतादि महाशक्ति संहता दक्षिणेश्वरनाहताम्नेन श्यामादंसोजडाय कालयागशक्तो महावेदवदागिनिवासन्मणिभुवनिलवनसुन्दरवजाधिकारो वेद रामयादवक्तवर्णमांसृष्टा गुडाणपीतमा समस्तमुक्तसुधालाकिन्यवासाधिष्ठानक्तात्लोकतमरो संपन्ना वेदो निष्मदोपेत बन्दिन्या समुदाय शक्तिदाकिनी नित्यतृप्त भक्तिर्मयिता महाबलया साक्षी शक्तिनिष्ठापरणरूपिणी माधवी मानसा माता मातकावर्ण महाकैलास महनीयादयामूर्ति महासाम्यषाणात्मविद्या महाविद्या जयविद्या कामसेविदाशी षोडशविद्याकोटकामकोटिकटाक्षं कमला कोटिसेविता सहस्रतातनिर्बालस्य हृदयासपिकतिगोणादादीपका दाक्षायणी दयितहन्ति दक्षिणादगोलदेगाक्षिदा गुरुमूर्ति गुरु गुणनिधे गोमाता गुह जन्मभो देवेश दण्डनीरसादहाक्षोप्रतिमुख्यान्दातिथिमण्डमुक्लात्मकलानाथकावेलापनमोदिनि सचामानि सव्यदक्षेदादिशक्ति अमेयात्मा परमा भावनाकृत अनेककोटि दिव्यविग्रह लिङ्गाय केवला गुह्य कैवल्यवदान स्तुपादवन्दन त्रिपुरादिवन्दन सिन्धु तिलकागमाशैलेन्द्रन गौव्यगन्धवदेवता विश्वदेवसोनगर्भवदावागदीश्वरी ध्यानगम्या वैच्छे ध्यानानन्दज्ञानविक सर्वेदां संवेद्य सत्यां लोकमुद्रा सा लीला ब्रह्माण्डमण्डला अदृशदृशग्दविनादिवेदयोगिनी योगदा योग्या योगानन्द शक्ति सोम सर्वदा सुप्रतिष्ठा सदा सद्योपदाय अष्टमोद दादाते लोकयातावदानेकाकिनि भूमोपणि द्वैतद्वैतवचितानन्दावस्थाबद्धात्मिकस्वरूपिणि विगते ब्रह्माणि भामि ब्रह्मानन्दवल्लभासोपगत्सेन भावभाव विभजता सुखाराजेशुमुखे शोभनशुभागते राजराजेश्वराजदायिनी राजवल्लभ राजपीठ निवेशता राजलक्ष्मी कोष्माता चतुरंगबलेश्वरी साम्राज्यदायिनी सत्यसागमेघनाधिक संहिता लोकशं सर्वदाति सावचे सत्यदानुरूपिणी देशकाल परिच्छिन्न सर्वगा सरस्वती शास्त्रविभां सर्वोपयुक्ता सम्प्रदायेश्वरी साध्वी गुरुमण्डरूपिणी कुलोतेन भगाराध्या मायामतिमतिमणिगणां बह्काराध्या कोमलाङ्गी गोप स्वतन्त्रा स्वतन्त्रेषु दक्षिणामूर्ति सनका संवाद क्षम्यानपदा शतकानन्दकलिका प्रेमोपमेन्द्र नामपारायण पीतानन्दिविचारेषु मुक्तिरुष्टानां मुक्तिदा मुक्तिरस्य प्रलयकरजामवन्द भवदावादाविष्टापापादौभाग्यतोडवातोडा जयभाग्यादिसन्धिका भक्तिगणागण। रूपपार्वदम्बोलि मुक्तदाग्रागमांगेश्वरी महाकाली महाकासा महासना अपर्णा चंडिका चंडा चंडा मुंड चोषात्मिका सौलोकिता देवता सौभाग्य त्र्यंबका त्रिगुणात्मिका स्वर्गा पवा शुद्ध जपा पुष्पाणि भागति ओजो ओजे दुति पाप देवता दुराड्या द्वादशा पाटलिक महतीमेन मण्डाक्ष्म विराड्या वेणोपा वीषा विष्णुमुखी प्रत्यगोपवाक्ष पाण्डुमार्ताण्डभयवाद्य मन्दिनशा दुपचेत् सत्यनन्दनन्दोप साम्यस्पाणकपद्यनि कलामाला कामदत्कामनिकामकला पुष्टाभोदना पूजा पुष्कर पुष्कर सत्य कल्पना अष्टाकांता कांता कांत मुक्त काम मुक्त लील मुक्त मुग्ध शिव अंतमुख समाध्य भयमुख तिष्ठात्मायणी निरामयान स्वात्मा मसपाकृति संसापकनिग्मासामुद्ध्यानपणिदक्षप्रियाग्निकत्यजमानस्वयमणि धर्मदा धनदाक्ष धनवदिनि विपप्या विपरूपा विश्वब्रह्मकायन विश्वगासा विद्यमावा वैष्णवी विष्णु अयोनियोनिलय गोष्ठक्लोपनवीय गोष्ठव्या वीय नैष्कमनाथ विज्ञान गणना कल्याण तत्त्वादिकत्वमय तत्त्वमत्वमणि सामगानप्या सोमसा शिवगुणि सव्यापाश्विका स्वरूपाणि स्वस्ता सुभा मधुवा धीर धीर समय चैतन्य समाध्य चैतन्य सदोदाष्टादानादिर्वदक्षण कौलिनी कवलानज्ञ कैवल्यव स्तोत्रप्रिया स्तुतिमति श्रुति संतत मनस्विनि मानवति माहेशि मंगलागतिः विश्वमाजगदात्ति विशालाक्षि प्रगल्भ मोदा मोदा मनोन्मणि वामकेशि मानस्ता वज्रणी वामकेश पंचयज्ञ पंच पंच पंचशायनि पंचमी पंचभूतेषि पंचंक्यो पंच शाश्वती शास्त्रैश्वर्या शर्मदा समुदाय दत्तन्य दैवनिजमनिक्षितिगुणामति गुणभूषित वाम अव्यशक्ति सयनाथ सदा वदितयुम्नि अव्यजय करणामोद दीपिका आबाल गोपुयद सर्वालङ्गशासना श्रीशक्तिनिलय श्रीमत्त्रिपुरसुन्दरी श्री शिवा शिवशक्तैक्य रूपिणी ललिताम्बिका एवं श्रीललिता देव्यां नाम्नां साहस्रकं जपु इति श्रीब्रह्माण्डपुराणे उत्तरकाण्डे अजग्रीवत्संवेद ललिता रहस्यनामस्तोत्रं समाप्तं। सिन्धूरानुग्रहाञ्जनेन माणिक्यमौली स्फुरातारानायकशेखरां स्मितमुखीं माबीनवक्षौहा माणिभ्यां मणिपूर्णरत्नस्का मुक्तोत्पलं बिभ्रतीं सौम्यामत्नकटक्षणां ध्यायेत् पदाम् अम्बिकां ललिताम्बिका शिवसक्त्यङ्गालमदेवतायै नमो नमः। ओम विकत्येन विकत्येन हितत् प्रदान स्वयमेव मातृक सुजीवन स्वाहा आदित्य दीप लोकशोभनादं नीलाकावणे लोकमाते पद्मप्रिया पद्मस्था पद्माक्षी पद्मोदय पद्ममुख्या पद्मादाय पद्मिनी पद्मगन्धिनी पुण्यगन्धिनी सपसनापदात् मुख्य चन्द्रप्रदान चन्द्रसहोदालौ पुण्यानि पुष्टादान पितृपुष्काणि शान्ताय शुक्लामय बिल्वा वशस्विनि वसुन्धाय उद्गाय हरिण्य दानदानकाय सिद्ध संशङ्कताय वराहवदन्यान् वाराह्यन रूपिण्यन गोदिन्नी गोला मुख्य विश्वेश्वरेण चक्रिणं शङ्किन्यं खड्गमात्तारे जगदीश्वरेण वन्दे अन्तिन्निनवगन्धे जम्बे जम्बिन्य मोहे मोहिनी नमः स्तम्भे स्तम्भिनि देवेश रत्नाय अष्टाभुजातु वस्तन्मत्तभयमङ्गस्ताय कपिलवासना पञ्चमिनि लोकेक्ष नीलामणिपान् अञ्जनाद्वितिकाक्ष संहारूढाय नमः திலோச்சனாய நம க்ஷாமாலய ஷாமலாய நம பாமாய நம ஈசான்ய நம நிறையார் வந்த இந்த மணி கணசமோபேதாய கபிலாய காலாத்மிகாய நம अंबिकाय जगदायिनी भक्तवासिनी गुणेशकलाय विद्याय नमः नित्याय विश्वशङ्के महारूपाय माहेश्वरि माहेन्द्रत्यं विश्वव्यापिनी देवाय नमः पशूनामकाय कालिकाय भयाद्य बलिमांसभ्य जय कृष्णाङ्गि परमेश्वरलुभा सुराणबुधाय ब्रह्मादां स्वरूपिणी सुराणबुधाय परागदे सम्बोधाय शोणिवस्ले वदन्यकोलामुख्य निष्कलाय शुभाध्याय अशुभवाक् अशुभवाहिन्यां शत्रुवाक् स्तम्भनकाय शत्रूणां घटिस्तम्भनकाय शत्रूणां मटिस्तम्भनकाय शत्रूणाम् अक्षस्तम्भनकाय शत्रूणां मुखस्तम्भनकाय शत्रूणां जिह्वास्तम्भन शत्रूणां लिङ्गकाय शस्त्राणि सर्वशत्रु क्षयकाय नमः सर्वशत्रु नकाय नमः सर्वशत्रु विद्वेषणकाय नमः भयभियान मन्त्रात्मिकाय तन्तुरूपाण तन्तुरूपाण प्रीतात्मिकाय देवाद्य देवदेव्याय नमः श्रेयस्काय चन्द्रपदवाय भक्तलक्ष्मीनाशिने निष्काय सम्पदाय सौख्यवादाय बहुवाय स्वप्नवादाय गण भगवत्यं ऐश्वर्य सर्वध्यासमाय सर्वलोकात्मिकाय नमः महिषासनाय भद्रवादाख्यम्बिकस्याः देवताय गो नमः जयायै नमः विजयाय नमः जयन्ती नमः अपादाय नमः दिव्यमोहिन्यं महायोगिन्यं सन्तुष्टाय नमः सिद्धमोहिन्यं गणेशयोगिन्यं नमः पेताशिनी नमः दाकिनी नमः काली नमः कालरात्रि नमः निश्चायै नमः नाङ्गायै नमः वेदाल्यै नमः ओं गाय नमः उद्दलकेशे नमः विरूपाक्षी नमः सुशङ्काङ्गी नमः नरभोजिनी नमः वेत्काय नमः वीरभात्राय नमः बेताय नमः दरोताकी नमः मन्त्रयोगिनी नमः गोरक्ताक्षे नमः। राक्षासि धूम्रक्षिणे वाराग्य नमः वेदवाहिनी नमः त्वशङ्के नमः नमः वीरकौमाय नमः धूमङ्की नमः महामाय नमः शक्रिणे नमः भैरवी नमः दीर्घलम्बोषणे नमः खड्गिने नमः यमदूती नमः मुण्डदाय नमः कलाहप्रियाय नमः चण्डिकाय नमः विशालरूपे नमः कङ्गाले नमः उमाय नमः शङ्कै नमः दुर्जादि नमः सच्छण्वयवा अधिसन्तुष्टभयवाय नमः भयवाय नमः चन्द्रभय उन्मत्तभयवा मेघनाथभयवा मनोवेगभयवाय नमः कालभयवाय नमः करालभयवाय निर्भयभयवाय ईशितभयवाय महाभयवाय नमः बाणभयवाय लोकबालभयवाय भूमिगर्भभयवाय नमः प्रलयभयवाय रुण्डमालभयवां संहाभयवान् अभयभयवान् महाकालभयवान् कुलबालभयवाय नमः विष्णुभयवान् कुलभयवान् विष्णुभयवान् स्मिङ्गदीक्षभयवाय नमः रक्ताङ्गणभयवाय नमः वडगुनाथभयवाय नमः अन्दाकभयवाय नमः वेदाक्षणभयवाय नमः प्रच्छण्डनभयवाय नमः गदाधभयवाय नमः मन्तभयवाय मन्तनायकभयवाय कपालभयवाय नमः बुद्धभयवाय नमः प्रजबाणभयवाय वज्रस्तभयवाय नमः कपालभयवाय नमः कपालभूषणभयवाय शशिवाहनभयवाय नमः सर्वभूतभयवाय नमः भयङ्करभयवाय नमः ईशानभयवाय नमः कलाङ्गणभयवाय नमः भुवनाथभयवाय महाभौतभयवाय नमः भूतवेतालभयवाय मुक्तिमुक्तिफलभय प्रदभयवाय नमः दक्षिणपीठस्थभयवाय वरदभयवाय नमः त्रिपुरात्मकभयवाय नमः पर्वतवाहनभयवाय नमः सर्वाज्ञभयवाय नमः सर्वदेवभयवाय नमः महात्रिनेत्रभयवाय नमः नानाविध परिमलपत्र पुष्पार्चनाक्षदान् समर्पयामि। உப்பு கீழத்துக்கு கோபீஜவல்லபாய பராய பரபுருஷாய பரமாத்மனே பரகர்மமந்தயந்த தந்தௌஷதாஸ்தான் சம்ம சம்மத்யோமோதி ஆயுவத்யவ சப்தநாசநாச ஏகாயுஷம் ஓம் நமோ பகவதே மகாசுனாதேவ ஜுவாலாபயோஷம் ஓம் பட் பம் பமனே பம் ஜோதிஷே சுவா வெண்ணத்துக்கு எவ்வளோ போட்டாங்க? வெண்ணத்துக்கு போடுங்க, இன்னும் கொஞ்சம் போயிட்டுருக்காங்க. ஓம் ஹேம் ஸ்ப ஸ்ப பஸ்ப பஸ்ப கோ கோ ஜன ரூப ஜட ஜட பிரஜட பிரஜட கஹ கஹ வம வந்தே வந்தே காதே காதே அகோராஸ்தா ஹோம் பட் மகாம் தேவதாभ्यो नमः அகோமூர்த்தி தேவதாய நமோ நமः. ஓம் ஓம் ஷம் कृष्णवासे महावदने महावदने महावयवे सजत्तोविद्युम्स निवामन्त्रचेदनिर्भूतान् बन्धपन्थविज्ञान चिन्त्यचिन्त्येवाणिकिन्द दुष्टान् पक्ष ज्वालाजिह्वे कालसंशय प्रत्यङ्गे क्षौं ह्रीं ओं पट् महाम्बिकस्य कूष्माण्ड प्रत्यङ्गा देवताय नमः वाहयामि। ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौः हनुमते रामदूताय लङ्काविध्वंसनाय शाकिनीडाकिनीविध्वंसनाय किलकिलभूभोकाय विभीषणाय हनुमद्देवाय ॐ ऐं ह्रीं श्रीं ह्रां ह्रीं ॐ पट् महाहनुमद्देवता कूष्माण्डस्वरूपेण आवाहयामि। क्रोधभैव उन्मत्तभैव कपालभैव भीष्णभय संहाभय वटकनाथ उन्मत्त कालभय स्वामिनः देवताभ्यो नमः। कालकाला विद्महे कालादि तन्नो कालभैव आवाहयामि कूष्माण्डस्वरूपदेवताय नमः। कपालभय संभावय देवताभ्यो पुष्पाणां समर्पयामि। వెత్తలపాకు సుగంధస్సునోహాం చతురాదరముక్తం పూజయంతి మంగళాకాళీ భద్రకాళీ కవాలిని దుర్గా క్షమాక్షివాదాప్తే స్వాహా సుధనమోస్తే కూష్మాండ దేవతాభ్యో నమః సమర్పయామి ధూపం సమర్పయామి. प्रोक्षां परिषिञ्जां बाणाय स्वा बाणाय स्वा बाणाय स्वा उदानाय स्वा महाताम्बूल रसफल कदलीफलं निवेदयामि। हस्तेभ्योऽर्घ्यं मग्नं समर्पयामि। पादेभ्यो भागं समर्पयामि। मुखेभ्यो समर्पयामि। हस्तभिक्षां समर्पयामि। महादेवताभ्यो नमः। ॐ मङ्गलमाङ्गल्ये शिवे सर्वासादिवे शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते। जयन्ति मङ्गलाकाली भक्तकाली कपालिनी दुर्गाक्षमाक्षिवादाते स्वाहा नमोऽस्ते। महादेवताभ्यो नमः। अनन्तकोटि पूर्वमङ्गलनिसाजनं ज्योतिः दीपं प्रज्वाल्य योभान् पुष्पं वेद पुष्पवान् प्रजावान् पुष्पवान् भवति एवं वेद योभान् आयुधनं वेदामायुधनवान् भवति। राजादिराजाय प्रसन्नदाहिनी नमो वयं वै क्षमणाय गमहे। समेका मागेश्वर महादेवताभ्यो नमः। वेदोत्तमन्त्रपुषाय पञ्चपुष्पाणि पादुकां सन्मङ्गलानि भवन्तु दास्तु। लोका समस्त सुखिनः भवन्तु तथास्तु। वायवे धन्यवम। एकं द्वे त्रीणि चत्वारि नैऋतिकवाद्येन ईशानाय प्रजापत्ये नमः स्वाहा। प्रजापत्यै धन्यमम। विश्वे चाराष्ट्रं ध्रुवं स्वाहा। अग्निं दूतमिनीमहे होतां। विश्वे चाराष्ट्रं ध्रुवं स्वाहा। अग्निं दूतमिनीमहे होतां। विश्वाराष्ट्रं ध्रुवं स्वाहा। अग्निं दूतमिनीमहे होतां। विश्वाराष्ट्रं ध्रुवं स्वाहा। अग्निं दूतं विनीमहे होतां। विश्वे संसाग्निश्राष्ट्रं ध्रुवं स्वाहा। अग्नये धन्नाम अभिगाय अभिगाय। तारानायकशेखां स्मृतमुखीं मापीनवक्षौहां पाणिभ्यां मणिपूर्णफलं बिभ्रतीं सौम्यामत्तकटस्थचरणां ध्यायेत् पराम् अम्बिकाम्। गणानां गणपतिमामहे गमन उपवशवर्तमं जय महागणाधिपतिं इदन्नमः। कवीनाम् उपमश्यवत्सवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनक्षण्वन्नोद्विसंग्लां नमः स्वाहा। श्रीं ग्लां सौजन्यस्मान् नमः स्वाहा। श्रीं क्लीं ग्लां ग्लां सौजन्यस्मान् नमः स्वाहा। श्रीं क्लीं ग्लां ग्लां गणपति सौजन्यस्मान् नमः स्वाहा। श्रीं क्लीं ग्लां ग्लां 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 सौजन्यस्मानाय नमः स्वाहा। श्रीं क्लीं ग्लां ग्लां सौजन्यस्मानाय नमः स्वाहा। श्रीं ह्रीं क्लीं ग्लां ग्लां सौजन्यस्मानाय नमः स्वाहा। गणानां गणपति वामहे गमन उपचमर्थं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनक्षण्वन्नोत्सान् स्वाहा। महागणाधिपतिं इदन्नाम इन्द्राय स्वाहा। अग्नये स्वाहा। शिवाय स्वाहा। नित्य स्वाहा। मङ्गलाय बुधाय च विष्णुकृष्णप्रसाहवेगेदवे नमः स्वाहा। महा अलग्रस्वामिनः देवताभ्यो नमः स्वाहा। सद्यो जातं प्रपद्यां सत्यो जाताय वै भवे भवे नाति भवे। கொஞ்சம் கொஞ்சமாக போடுங்க. सद्यो जातं प्रपद्यां सत्यो जाताय वै भवे भवे नाति भवे। லாஸ்ட் லாஸ்ட் भवे भवे नाति भवे भवस्वमं भवोद्भवाय नमः स्वाहा। स्वाहा சொல்லும்போது மட்டும் போடுங்க. சர்வேभ्यो நமஸ்தே உத்யோக நம ஸ்வாஹா. அந்த பையில சிகப்பு கலர் பூவா மல்லிப்பூவா வச்சுதான் பாருங்க. ஸ்வாஹா. ஓம் தத்புருஷா வித்மஹே மகாதேவாய தன்னோ ஸ்வாஹா. தத்புருஷ மகாதேவ தன்னோ ஸ்வாஹா. ईशानस विद्यानां ईश्वर ब्रह्माधिपति ब्रह्मणोद्भव शिवो सदाशिवो ओं स्वाहा। वामदेवा नमो ज्येष्ठाय नमः श्रेष्ठाय नमः कलाय नमः कलविघ्न बलाय சிவோ மே சதா சிவோம் ஸ்வாஹா. இப்போ வேணாம், அது துர்காக்கு பண்ணும்போது அப்போ போட்டுக்கலாம். இப்போ அது மட்டும் போடலாம். இப்போ சிவன் தத்புருஷ வித்மஹே மகாதேவ தன்னோ பிரச்சோதயாத் ஸ்வாஹா. அகோ ஏ ஏ அகோ ஏ ஏ அகோ ஏ அகோ ஏ நமஸ்தே स्वाहा। अगो ए अगो ए गो गो सर्वेभ्यः सर्वेभ्यो नमस्ते उद्रूपेभ्यः स्वाहा। ईशानस विद्यानाम् ईश्वरस भूतानां ब्रह्माधिपति ब्रह्मणोधिपति शिवो मे अस्तु सदा शिवोऽहं स्वाहा। ईशानस विद्यानाम् ईश्वरस भूतानां ब्रह्माधिपति ब्रह्मणो शिवो मे सदा शिवोऽहं स्वाहा। ॐ उग्ररूपाय धीमहि तन्नो मुनीश्वर स्वामी प्रचोदयात् स्वाहा। उग्ररूपाय धीमहि तन्नो मुनीश्वर स्वामी प्रचोदयात् स्वाहा। वज्रनखाय विद्महे उग्ररूपाय तन्नो मुनीश्वर स्वामी प्रचोदयात् स्वाहा। तत्पुरुषाय विद्महे उग्ररूपाय तन्नो मुनीश्वर स्वामी प्रचोदयात् स्वाहा। तत्पुरुषाय विद्महे उग्ररूपाय तन्नो मुनीश्वर प्रचोदयात् स्वाहा। महामुनीश्वर स्वामी देवताभ्यो नमः स्वाहा। महादुर्गा परमेश्वरी नमः बुधवात्तालि वात्तालि वाहि वाहि एवं अन्य अन्य नमः जम्बे मोहिम नमस्तम्बे सदुष्टुष्टानां सर्वेषां सर्वाक्कसिक्षमुखजिह्वा समुखशैतुमस्मै क्लौं डह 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 डुमस्यापट स्वाहा। ॐ मुषं कृष्णवासे संहवदने महावदने महाभैयवे चतुर्वद्दुं शनिवामन्ते च भूतान् बन्धपन् विज्ञान चिन्तिवान दुष्टान् पक्ष पक्ष ज्वाला जिह्वेकदंसे प्रत्यङ्गशमुपटम स्वाहा। ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौ ॐ नमो भगवते मातङ्गेश्वरी। स्वाहा। ऐं ह्रीं श्रीं शिवशक्त्यङ्गाळपरमेश्वरी नमः स्वाहा। ऐं ह्रीं श्रीं शिवशक्त्यङ्गाळपरमेश्वरी नमः स्वाहा। ऐं ह्रीं श्रीं शिवशक्त्यङ्गाळपरमेश्वरी नमः स्वाहा। ऐं ह्रीं श्रीं शिवशक्त्यङ्गाळपरमेश्वरी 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 स्वाहा। பூ எடுத்துக்கோங்க. ऐं ह्रीं श्रीं शिवशक्ति अङ्गाळपरमेश्वरी स्वाहा। ऐं श्रीं शिवशक्ति अङ्गाळपरमेश्वरी स्वाहा। अङ्गाळपरमेश्वरी स्वाहा। ऐं शिवशक्ति अङ्गाळपरमेश्वरी स्वाहा। ऐं शिवशक्ति अङ्गाळपरमेश्वरी स्वाहा। ऐं शिवशक्ति अङ्गाळपरमेश्वरी स्वाहा। ऐं शिवशक्ति अङ्गाळपरमेश्वरी स्वाहा। ऐं ह्रीं श्रीं शिवशक्ति अङ्गाळपरमेश्वरी स्वाहा। ऐं ह्रीं श्रीं शिवशक्ति अङ्गाळपरमेश्वरी स्वाहा। जयन्ति मङ्गला काली भद्रकाली कपालिनी दुर्गा शिवादाते स्वाहा नमोस्तुते स्वाहा। जयन्ति मङ्गला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवादाते स्वाहा नमोस्तुते स्वाहा। जयन्ति मङ्गला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवादाते स्वाहा नमोस्तुते स्वाहा। जयन्ति मङ्गला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवादाते स्वाहा नमोस्तुते स्वाहा। जयन्ति मङ्गला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवादाते स्वाहा नमोस्तुते स्वाहा। जयन्ति मङ्गला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवादाते स्वाहा नमोस्तुते स्वाहा। जयन्ति मङ्गला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवादाते स्वाहा नमोस्तुते स्वाहा। जयन्ति मङ्गला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवादाते स्वाहा नमोस्तुते स्वाहा। जयन्ति मङ्गला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवादाते स्वाहा नमोस्तुते स्वाहा। जयन्ति मङ्गला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवादाते स्वाहा नमोस्तुते स्वाहा। जयन्ति मङ्गला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवादाते स्वाहा नमोस्तुते स्वाहा। जयन्ति मङ्गला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवादाते स्वाहा नमोस्तुते स्वाहा। जयन्ति मङ्गला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवादाते स्वाहा नमोस्तुते स्वाहा। जयन्ति मङ्गला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवादाते स्वाहा नमोस्तुते स्वाहा। जयन्ति मङ्गला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवादाते स्वाहा नमोस्तुते स्वाहा। जयन्ति मङ्गला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवादाते स्वाहा नमोस्तुते स्वाहा। जयन्ति मङ्गला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवादाते स्वाहा नमोस्तुते स्वाहा। जयन्ति मङ्गला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवादाते स्वाहा नमोस्तुते स्वाहा। जयन्ति मङ्गला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवादाते स्वाहा नमोस्तुते स्वाहा। जयन्ति मङ्गला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवादाते स्वाहा नमोस्तुते स्वाहा। जयन्ति मङ्गला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवादाते स्वाहा नमोस्तुते स्वाहा। जयन्ति मङ्गला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवादाते स्वाहा नमोस्तुते स्वाहा। जयन्ति मङ्गला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवादाते स्वाहा नमोस्तुते स्वाहा। जयन्ति मङ्गला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवादाते स्वाहा नमोस्तुते स्वाहा। जयन्ति मङ्गला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवादाते स्वाहा नमोस्तुते स्वाहा। महाकालिकाम्बिका देवता ओम श्रीं ह्रीं क्लीं महादेवताभ्यो नमः। महालक्ष्मीकस्या देवताय नमः स्वाहा। ओम श्रीं ह्रीं कमले कमलालय प्रसीद प्रसीद महालक्ष्मी नमः स्वाहा। श्रीं ह्रीं क्लीं कमले कमलालय प्रसीद प्रसीद महालक्ष्मी नमः स्वाहा। श्रीं ह्रीं क्लीं कमले कमलालय प्रसीद प्रसीद महालक्ष्मी नमः स्वाहा। श्रीं ह्रीं क्लीं कमले कमलालय प्रसीद प्रसीद महालक्ष्मी नमः स्वाहा। श्रीं ह्रीं क्लीं कमले कमलालय प्रसीद प्रसीद महालक्ष्मी नमः स्वाहा। श्रीं ह्रीं क्लीं कमले कमलालय प्रसीद प्रसीद महालक्ष्मी नमः स्वाहा। श्रीं ह्रीं क्लीं कमले कमलालय प्रसीद प्रसीद महालक्ष्मी नमः स्वाहा। श्रीं ह्रीं क्लीं कमले कमलालय प्रसीद प्रसीद महालक्ष्मी नमः स्वाहा। श्रीं ह्रीं क्लीं कमले कमलालय प्रसीद प्रसीद महालक्ष्मी नमः स्वाहा। श्रीं ह्रीं क्लीं कमले कमलालय प्रसीद प्रसीद महालक्ष्मी नमः स्वाहा। सर्वमङ्गलमाङ्गल्ये ते सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायण नमोऽस्तुते नमः स्वाहा। सर्वमाङ्गल माङ्गल्ये सर्वार्थसाधके शरण्ये त्र्यम्बके देवीं नारायण नमोस्तुते स्वाहा। सर्वमाङ्गल माङ्गल्ये सर्वार्थसाधके शरण्ये त्र्यम्बके गौर्ये नारायण नमोस्तुते स्वाहा। सर्वमाङ्गल माङ्गल्ये சர்வார்த்தாதிகே சரண்யே திரியம்பகே கௌரி நாராயண நமோஸ்துதே ஸ்வாஹா. அது போட்டு அது கொஞ்சம் எடுத்துக்கங்க. சர்வமாங்கல மாங்கல் அது வேணாம், அது மட்டும் தான் லாஸ்ட்டில் போடுங்க. ஓம் சர்வமாங்கல மாங்கல்யே சர்வார்த்தாதிகே சரண்யே திரியம்பகே கௌரி நாராயண நமோஸ்துதே ஸ்வாஹா. சர்வமாங்கல மாங்கல்யே சர்வார்த்தாதிகே சரண்யே திரியம்பகே கௌரி நாராயண நமோஸ்துதே ஸ்வாஹா. சர்வமாங்கல மாங்கல்யே சர்வார்த்தாதிகே சரண்யே திரியம்பகே கௌரி நாராயண நமோஸ்துதே ஸ்வாஹா. सर्वमांगल मांगल्ये ते सर्वार्थसाधके शरण्ये त्र्यंबके गौरी नारायण नमोस्ते स्वाहा। सर्वमांगल मांगल्ये ते सर्वार्थसाधके शरण्ये त्र्यंबके गौरी नारायण नमोस्ते स्वाहा। सर्वमांगल मांगल्ये ते सर्वार्थसाधके शरण्ये त्र्यंबके गौरी नारायण नमोस्ते स्वाहा। सर्वमांगल मांगल्ये ते सर्वार्थसाधके शरण्ये त्र्यंबके गौरी नारायण नमोस्ते स्वाहा। सर्वमांगल मांगल्ये ते सर्वार्थसाधके शरण्ये त्र्यंबके गौरी नारायण नमोस्ते स्वाहा। सर्वमांगल मांगल्ये ते सर्वार्थसाधके शरण्ये त्र्यंबके देवी नारायण नमोस्ते स्वाहा। सर्वमांगल मांगल्ये ते सर्वार्थसाधके शरण्ये त्र्यंबके गौरी नमोस्ते स्वाहा. ரெண்டு பேர் போடுங்க. सर्वमांगल मांगल्ये ते सर्वार्थसाधके शरण्ये त्र्यंबके गौरी नारायण नमोस्ते स्वाहा. सर्वमांगल मांगल्ये ते सर्वार्थसाधके शरण्ये त्र्यंबके गौरी नारायण नमोस्ते स्वाहा. कात्यायन विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् स्वाहा. कात्यायन विद्महे कन्याकुमारी तन्नो दुर्गे प्रचोदयात् स्वाहा. कात्यायन विद्महे तन्नो दुर्गे प्रचोदयात् स्वाहा. कात्यायन विद्महे कन्याकुमारी तन्नो दुर्गे प्रचोदयात् स्वाहा. कात्यायन विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् स्वाहा. कात्यायन विद्महे कन्याकुमारी तन्नो दुर्गे प्रचोदयात् स्वाहा. कात्यायन विद्महे कन्याकुमारी तन्नो दुर्गे प्रचोदयात् स्वाहा. कात्यायन विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् स्वाहा. कात्यायन विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् स्वाहा. कात्यायन विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् स्वाहा. कात्यायन विद्महे कन्याकुमारी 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 तन्नो दुर्गे प्रचोदयात् स्वाहा. कंगाली विद्महे श्मशान वासिनी धीमहि तन्नो काटयम प्रचोदयात् स्वाहा. कंगाली विद्महे श्मशान वासिनी तन्नो काटय प्रचोदयात् स्वाहा. कंगाली विद्महे श्मशान वासिनी धीमहि तन्नो काटय प्रचोदयात् स्वाहा. कंगाली विद्महे श्मशान वासिनी तन्नो काटय प्रचोदयात् स्वाहा. कंगाली विद्महे श्मशान वासिनी तन्नो काटय प्रचोदयात् स्वाहा. कंगाली विद्महे श्मशान वासिनी धीमहि तन्नो काटय प्रचोदयात् स्वाहा. कंगाली विद्महे श्मशान वासिनी धीमहि तन्नो काटय प्रचोदयात् स्वाहा. कंगाली विद्महे श्मशान वासिनी धीमहि तन्नो काटय प्रचोदयात् स्वाहा. कंगाली विद्महे श्मशान वासिनी धीमहि तन्नो काटय प्रचोदयात् स्वाहा. कंगाली विद्महे श्मशान वासिनी धीमहि तन्नो काटय प्रचोदयात् स्वाहा. कंगाली विद्महे श्मशान वासिनी धीमहि तन्नो काटय प्रचोदयात् स्वाहा. उग्रनकाय विद्महे सिंहमुखाय धीमहि तन्नो प्रत्यङ्ग प्रचोदयात् स्वाहा. महाउग्राय विद्महे सिंहमुखाय धीमहि तन्नो प्रत्यङ्ग प्रचोदयात् स्वाहा. उग्रनो प्रत्यङ्ग प्रचोदयात् स्वाहा. महादेवता स्वाहा. सच्चिदानन्दाय विद्महे सद्गुरुनाथाय धीमहि तन्नो मौनाथ गोस्वामी प्रचोदयात् स्वाहा. सच्चिदानन्दाय विद्महे सद्गुरुनाथाय धीमहि तन्नो मौनाथ गोस्वामी प्रचोदयात् स्वाहा. सच्चिदानन्दाय विद्महे सद्गुरुनाथाय धीमहि तन्नो मौनाथ गोस्वामी प्रचोदयात् स्वाहा. सच्चिदानन्दाय विद्महे सद्गुरुनाथाय धीमहि तन्नो मौनाथ गोस्वामी प्रचोदयात् स्वाहा. सच्चिदानन्दाय विद्महे सद्गुरुनाथाय तन्नो मौनाथ गोस्वामी प्रचोदयात् स्वाहा. सच्चिदानन्दाय विद्महे सद्गुरुनाथाय धीमहि तन्नो मौनाथ गोस्वामी प्रचोदयात् स्वाहा. सच्चिदानन्दाय विद्महे सद्गुरुनाथाय तन्नो मौनाथ गोस्वामी प्रचोदयात् स्वाहा. सच्चिदानन्दाय विद्महे सद्गुरुनाथाय धीमहि तन्नो मौनानन्द गुरुस्वामी प्रचोदयात् स्वाहा. सद्गुरुनाथ तन्नो उन्नामलै अंबिका प्रचोदयात् स्वाहा. उन्नामलै अंबिका प्रचोदयात् स्वाहा. उन्नामलै अंबिका प्रचोदयात् स्वाहा. सद्गुरुनाथाय विद्महे सच्चिदानन्दाय विद्महे सद्गुरुनाथाय धीमहि सच्चिदानन्दाय विद्महे तन्नो कडप्पा प्रचोदयात् स्वाहा. सद्गुरुनाथाय विद्महे सच्चिदानन्दाय धीमहि तन्नो सद्गुरुनाथ प्रचोदयात् स्वाहा. सच्चिदानन्दाय विद्महे सद्गुरुनाथाय तन्नो कडप्पा प्रचोदयात् स्वाहा. सद्गुरुनाथाय विद्महे सच्चिदानन्दाय तन्नो कडप्पा प्रचोदयात् स्वाहा. महादेवताय ஆதிசக்தி அங்காளம்மா தேவிமயம் மர்பிடவும் ஹலசூரு. வினோத்குமார் சுவாமி பூஜை பாம்பு போன்ற நெருப்பு எழும். அம்மா சக்தி தோன்றும் போது முழு கோயிலும் அவளுடைய வலிமையை உணரும். மஞ்சள் அபிஷேகம், பிரகாசமாக பாயும் தங்கம் மஞ்சள். அவளுவகழும் நிழலையும் ஒவ்வொரு துக்கத்தின் தடயத்தையும் நீக்குகிறாள். சிவசக்தி அங்காளம்மா. குங்கும அபிஷேகம், புனித சிவப்பு குங்குமம் பிரகாசிப்பதால் அவளுடைய தெய்வீக அழகு நெருப்பைப் போல மலர்கிறது. சிவசக்தி அங்காளம்மா. விபூதி அபிஷேகம், புனித சாம்பல் வழங்கப்படும் போது கடந்த கால சுமைகள் அனைத்தும் உருகும். சிவசக்தி அங்காளம்மா. பஞ்சயம் சந்தனம் அபிஷேகம், சந்தனத்தின் நறுமண ஆன்மாவை அமைதிப்படுத்துகிறது. ஒவ்வொரு சுவாசத்திலும் அவள் அமைதியை பரப்புகிறாள். சிவசக்தி அங்காளம்மா. அபிஷேகம், தூய பால் அவள் மீது பாயும் போது எல்லா பாவங்களும் கவலைகளும் கழுவப்படும். சிவசக்தி அங்காளம்மா. நெய் அபிஷேகம், ஒளிரும் நெய் அபிஷேகத்துடன் இதயம் ஆழ்ந்தழும் அமைதியையும் அரவணைப்பையும் பெறுகிறது. சிவசக்தி அங்காளம்மா. தேங்காய் நீர் அபிஷேகம், குளிர்ந்த தேங்காய் நீரில் படைக்கப்படுவதால் நெகிழ்ச்சி இலைகள் தூய்மை உய்வடிக்கிறது. சிவசக்தி அங்காளம்மா. தேன் அபிஷேகம், தூய தேனின் இனிமை போல அவள் அன்பு மற்றும் கருணையால் ஆசீர்வதிக்கிறாள். சிவசக்தி அங்காளம்மா. கரும்பு சாறு அபிஷேகம், கரும்பு சாறு கருணை போல பாய்கிறது. கடினமான தருணங்களை கூட மென்மையாக்குகிறது. சிவசக்தி அங்காளம்மா. பஞ்சாமிர்தம் அபிஷேகம், ஐந்து புனித சாரங்கள் ஒன்றாக இணைகின்றன. அவளுடைய ஆசீர்வாதங்கள் முடிவில்லாமல் பெருகும். சிவசக்தி அங்காளம்மா. பாஞ்சாநீர் அபிஷேகம், மென்மையான ரோஜா நீர் பிரசாதத்துடன் அவள் அமைதியையும் தெய்வீக அன்பையும் பொழிகிறாள். சிவசக்தி அங்காளம்மா. மங்களார்த்தி, புனித சுடரின் பிரகாசத்தில் அவளுடைய ஆசீர்வாதங்கள் தங்க ஒளியைப் போல பொழிகின்றன. அவளுடைய கண்களை பார்க்கும்போது என் இதயம் முழுமையாக நிரம்புகிறது. சிவசக்தி அங்காளம்மா, என் வாழ்க்கையின் ஆசீர்வாதம். हस्ते कपालम् आनरायणादं आसनं पद्मनमो नमः। सिन्धुवानन्दाञ्जनेनां माणिक्यमौली स्फुरातानाभिषेकस्मितमुखीं नाभीनक्षोहां वाणीभ्यां मणिपूर्णात्मसकां रक्तोत्पलं बिभ्रतीं सौम्यामत्नकटस्थरक्तचरणां ध्यायेत् पराम् अम्बिकां ध्यायामि। वामदे चन्द्रां चिकिप्रदायणकम् ओत्तवदं कुचितं शब्दे स्वस्ति कुण्डलं नमदं वामाभ्यामहेश्वरेण महादेवोऽसं श्रीमाता श्री महाराज्ञी श्रीमत्सिंहासनेषु शितकण्ठसम्भूता देवता समुद्रस्थावादो बाहु सन्नत राजप्रभाषाढ्याङ्गोदाङ्गानुशमनोपेक्षोदण्ड पञ्चधन्वानुसाय शिवशक्तिकस्याः महादुर्गापरमेश्वरी ललिताम्बिका सहितायाः शिवशक्त्यङ्गालपरमेश्वरी कालिकाम्बिका श्मशानवासिनी काटयम्बिकस्याः देवताव्रतानाविध हरिमल अत्र पुष्पाक्षणान् समर्पयामि, पुष्पमालिकान् समर्पयामि, पुष्पं समर्पयामि महानैवेद्यम्। कालिकाम्बिका जय जय महाविद्युमो देवता भूतनाः जय जय पार्वतीपते हर हर महादेव। திருநாவலீஸ்வரே போற்றி. शिवाय।